नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भ्वादिप्रकरण पाठे अद्य विंशत्यधिकशततमे पाठे समेषां भवतां श्रोतॄणां हार्दिकं स्वागतम् अस्ति। विगते पाठे स्थायी ओप्यायी वृद्धौ इति धातुपर्यन्तं कतिपय धातूनां रूपाणि निगदितानि। दीपजनबुध इति सूत्रस्य चिणोलुक् इति सूत्रस्य च अर्थः कथितः। ततः अग्रे अद्य तायृ संतानपालनयोः इति धातुम् आरभ्य केषाञ्चित् धातूनां रूपाणि निगद्यन्ते। तत्र प्रथमः तायृ धातुः वर्तते। अयं ऋदित् वर्तते। धातोः अर्थः अस्ति संतानः। संतानः इत्यस्य अर्थः स्पष्टीकृतः ग्रन्थकृता संतानः प्रबन्धः। प्रबन्धनं प्रकर्षेण बन्धनं पालनं च इति उभौ अर्थौ स्तः। धातोः रूपाणि लटि लकारे तायते, लिटि लकारे तताये। ताय धातोः लिटि प्रथम पुरुष एकवचने तादेशे तस्य स्थाने एषादेशे धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अलादिशेषे आकारस्य ह्रस्वः इति ह्रस्वे तताये सम्मेलने तताये तताये ततायाते ततायिरे ततायिषे ततायाते ततायिध्वे ततायिध्वे रूपद्वयं भवति। इणः परः इट वर्तते, तस्मात् परः लिटः धकारः वर्तते, तस्य धत्वं विभाषेटः इति सूत्रेण विकल्पेन भवति। तताये ततायिवहे ततायि। लुटि तायिता, लिटि तायिष्यते, लोटि तायतां, लङि अतायत, विधिलिङि तायेत, आशीर्लिङि तायिशिष्ट, लुङि उक्तं पूर्वं दीपजन बुध पूरि तायि प्यायिभ्योऽन्यतरस्याम् इति सूत्रेण यथा प्याय धातोः परस्य च्लेः चिणादेशो भवति त शब्दे परे, तथैव ताय धातोः अपि परस्य च्लेः स्थाने सिजादेशं बाधित्वा चिणादेशो भवति। अतः प्रथम पुरुषैक वचने रूपं भवति अतायि। च्लेः स्थाने चिणादेशे कृते ततः परस्य त शब्दस्य चिणो लुक् इति सूत्रेण लुकि कृते अतायि सम्मेलने अतायि इति रूपं पाक्षिकं विकल्पेन भवति। चिणादेशः चिणादेशाभावे च्लेः स्थाने सिजादेशे सिचः इडागमे षत्वे ष्टुत्वे अतायिष्ट इत्यपि रूपम्। अतायि अतायिष्ट अतायिषाताम् अतायिषत, अतायिष्ठाः अतायिषाथाम् अतायिध्वम् अतायिध्वम्, अतायिषि अतायिष्वहि अतायिष्महि, लृङि अतायिष्यत। एवं ताय धातोः रूपाणि उक्तानि। ग्रन्थकृता अपि लटि तायते लिटि तताये लुङि अतायि अतायिष्ट इति रूपद्वयम् उक्तम्। अग्रे धातुः अस्ति शल चलन संवरणयोः। चलने अर्थे संवरणे च अर्थे विद्यते। शल धातोः रूपाणि लटि शलते, लिटि एत्वाभ्यास लोपेन शैले शैलाते शैलिरे, लुटि शलिता लिटि शलिष्यते, लोटि शलतां लङि अशलत, विधिलिङि शलेत, आशीर्लिङि शलिशिष्ट, लुङि
अशलिष्ट लृङि अशलिष्यत। ततः परम वल वल्ल संवरणे संचरणे च वकारादि धातु वर्तेते। एकः वल धातुः अपरः वल्ल धातुः। अनयोः धातोः अर्थौ स्तः संवरणं संचरणं च। तत्र वल धातोः रूपाणि लटि वलते लिटि ववले वादित्वात् एत्वाभ्यास लोपौ न भवतः। लुटि वलिता लृटि वलिष्यते लोटि वलताम लङि अवलत विधिलिङि वलेत आशीर्लिङि वलिशिष्ट लुङि अवलिष्ट लृङि अवलिष्यत। वल्ल धातोः लटि वल्लते लिटि ववल्ले लुटि वल्लिता लृटि वल्लिष्यते लोटि वल्लताम लङि अवल्लत विधिलिङि वल्लेत आशीर्लिङि वल्लिशिष्ट लुङि अवल्लिष्ट लृङि अवल्लिष्यत। ववले ववल्ले लिटि रूपाणि द्वयोः धातयोः एकैकं उक्तमस्ति, रूपम् उक्तमस्ति। मल मल्ल धारणे धारणे अर्थे एतौ द्वौ धातु वर्तेते। एकः मल धातुः अपरः संयुक्तः लकारद्वय विशिष्टः मल्ल धातुः। मल धातोः रूपाणि मलते लटि लिटि एत्वाभ्यास लोपेन मेले मेले मेलाते मेलिले। लुटि मलिता लृटि मलिष्यते लोटि मलताम लङि अमलत विधिलिङि मलेत आशीर्लिङि मलिशिष्ट लुङि अमलिष्ट लृङि अमलिष्यत। एवं मल्ल धातोः रूपाणि लटि मल्लते लिटि ममल्ले अस्य तु एत्वाभ्यास लोपो न भवतः। संयोगः अत्र वर्तते लकारयोः। तस्मात् कारणात् असंयुक्त हल मध्यस्थस्य अकारस्य अभावात्। लिटि मल्लते ममल्ले लुटि मल्लिता लृटि मल्लिष्यते लोटि मल्लताम लङि अमल्लत विधिलिङि मल्लेत आशीर्लिङि मल्लिशिष्ट लुङि अमल्लिष्ट लृङि अमल्लिष्यत। ग्रन्थेपि मल धातोः लिटि मेले इति उक्तमस्ति, मल्ल धातोः ममल्ले इति। अग्रे भल भल्ल परिभाषण हिंसा दानेषु द्वौ धातु वर्तेते। परिभाषणे अर्थे हिंसायाम अर्थे दाने च अर्थे। तत्र भल धातोः रूपाणि लटि भलते लिटि बभले अस्य लृण् निमित्तकादेशादित्वात् एत्वाभ्यास लोपो न भवतः। बकारस्य जस्त्वेन अभ्यासे चर्च इत्यनेन बकारादेशो भवति। अतः लिटि बभले लुटि भलिता लृटि भलिष्यते लोटि भलताम लङि अभल्लत अभलत विधिलिङि भलेत आशीर्लिङि भलिशिष्ट लुङि अभलिष्ट लृङि अभलिष्यत। भल्ल धातोः लटि भल्लते लिटि बभल्ले लुटि भल्लिता लृटि भल्लिष्यते लोटि भल्लताम लङि अभल्लत विधिलिङि भल्लेत आशीर्लिङि भल्लिशिष्ट लुङि अभल्लिष्ट लृङि अभल्लिष्यत। बभले बभल्ले इति लिटि एकैकं रूपम् उक्तं द्वयोः धातोः। अग्रे कल शब्द संख्यानयोः कल धातुः अर्थ वर्तते कले अर्थे संख्याने च अर्थे शब्दे अर्थे संख्याने च अर्थे संख्या गणनम संख्यानम। कल धातोः रूपाणि लटि कलते लिटि चकले अस्यापि लृण् निमित्तकादेशादित्वात् एत्वाभ्यास लोपो न भवतः।
लुटी कलिता लृटी कलिष्यते लोटी कलताम लंगी अकलता विधिलिंगी कलेत आशीर्लिंगी कलिशिष्ट लुंगी अकलिष्ट लिंगी अकलिष्यत। कल्ल अव्यक्ते शब्दे कल्ल धातु वर्तते अव्यक्ते अस्पष्टे ध्वनौ अर्थे। लटी कल्लते लिटी चकल्ले लुटी कल्लिता लिटी कल्लिष्यते लोटी कल्लताम लंगी अकल्लत विधिलिंगी कल्लेत आशीर्लिंगी कल्लिशिष्ट लुंगी अकल्लिष्ट लिंगी अकल्लिष्यत। अशब्दे इति स्वामी स्वामी आचार्यः वदति यत अयम धातुः कल्ल धातुः अशब्दे अर्थे शब्दाभावे अर्थे मौनी मौन धारणे तूष्णीम धारणे वर्तते। अशब्दस् तूष्णीम भाव इति च व्याख्यातम् अपि अशब्दः अर्थात् तूष्णीम भाव मौन धारणम्। तेव्री देव्री देवने देवनम देव धातोः अनेके अर्थाः सन्ति ते सर्वे अर्थाः देवन शब्देन ग्रहीतुं शक्यन्ते। दिवु क्रीडा विजिगीषा व्यवहार द्युति स्तुति बोध मद स्वप्न कांति गतिषु दिवादौ प्रथमो धातुः। देवने अर्थे दिव धात्वर्थे एतौ उभौ धातु विद्येते तत्र देव धातोः रूपाणि लटि तेवते लिटि तितेवे लुटि तेविता लृटि तेविष्यते लोटि तेवताम लंगी अतेवता विधिलिंगी तेवेत आशीर्लिंगी तेविशिष्ट लुंगी अतेविष्ट लिंगी अतेविष्यत। एवमेव देव धातोः रूपाणि लटि देवते लिटि दिदेवे लुटि देविता दृटि देविष्यते लोटि देवताम लंगी अदेवता विधिलिंग देवेत आशीर्लिंगी देविशिष्ट लुंगी अदेविष्ट लिंगी अदेविष्यत। अनयोः धातोः लिटि एकैकं रूपम् उक्तम् अस्ति तितेवे दिदेवे इति। अग्रे अनेके धातवः सहैव पठिताः सन्ति। शेव्री गेव्री ग्लेव्री पेव्री मेव्री म्लेव्री सेवने सेवायाम अर्थे एते सर्वे धातवः वर्तन्ते। तत्र आदिः शोपदेशः धात्वादेः सहसः इति मूर्धन्यस्य शस्य स्थाने दन्त्यः सकारादेशो भवति। सर्वेषु धातुषु ऋकारः इत्संज्ञकः वर्तते। तस्य फलं बारंबारम् उक्तम् नागलोपि शास्त्रविदिताम् इति चङ्परेणौ उपधाया ह्रस्वस्य निषेधः। सेव धातोः रूपाणि अयं धातुः प्राचुर्येण प्रयुक्तः शास्त्रेषु काव्येषु लोकव्यवहारे च। सेवते गुरु शुश्रूषया विद्या शुश्रूषा सेवा। सेवस्व साधु पुरुषान साधु पुरुषान सेवस्व भजस्व भज सेवायाम। सेव धातोः रूपाणि लटि सेवते सेवेते सेवन्ते सेवसे सेवेते सेवध्वे सेवे सेवावहे सेवामहे अहर्निशं सेवामहे प्रसिद्धं वाक्यमस्ति। कस्य विभागस्य अस्ति घोषवाक्यमिदम् अहर्निशं सेवामहे। संचार विभागस्य वाक्यमस्ति अहर्निशं सेवामहे। तारप्रेषणम् अहर्निशं प्रचलति। तथा रेल विभागोऽपि अहर्निशं सेवां करोति। यान विभागोऽपि सेवां करोति। एवं बहवः विभागाः सन्ति ये अहर्निशं सेवन्ते जनताः।
अस्य धातोः लिटि शिशेवे शिशेवाते शिशेविरे शिशेविसे शिशेवाते शिशेविद्वे शिशेविड्वे इन वर्तते वकारः तस्मात् परः एट् तस्मात् परस्य धकारस्य ढत्वं विकल्पेन शिशेवे शिशेविवहे शिशेविमहे सर्वेषु रूपेषु अभ्यासात् परस्य सकारस्य आदेश प्रत्यययोः इत्यनेन मूर्धन्यादेशो भवति। प्रथमः अभ्यासस्थः सकारः दन्त्यः तस्मात् परः उत्तरखण्डस्य सकारः मूर्धन्यादेशेन मूर्धन्यो भवति। लुटि सेविता लिटि सेविष्यते लोटि सेवतां लङि असेवत विधिलिङि सेवेत आशीर्लिङि सेविशिष्ट लुङि असेविष्ट लिङि असेविष्यत। अस्य सेवधातोः सकारस्य परिनिवि इत्येतेभ्यः उपसर्गेभ्यः परस्य षत्वं भवति। सूत्रम् उक्तं पूर्वं परिनिविभ्यः सेव सीत साय सिवु सः सुट् स्तुस्वन्याम्। अत्र प्रथमः एव धातुः सेव धातुः वर्तते। परिनिविभ्यः उपसर्गेभ्यः परेषां सेवादीनां धातूनां सकारस्य मूर्धन्यो भवति। परि इत्युपसर्गात् परस्य सेवते इत्यस्य सकारस्य मूर्धन्ये कृते परिसेवते ग्रन्थकारेण लिखितम् अपि परिनिविभ्यः इति षत्वं परिसेवते। शिशेवे लिटि अभ्यासात् परस्य सकारस्य आदेश प्रत्यययोः इत्यनेन षत्वं भवति उक्तं पूर्वम्। अयं सोपदेशोऽपि इति न्यासकारादयः न्यासकारः काशिकायाः टीकाकारः वदति यद् अयं सोपदेशोऽपि वर्तते। उपदेशावस्थायाम् आदिः दन्त्यः एव सकारः अस्ति अयमपि एकः पक्षः इति तेषां मतमस्ति न्यासकारादीनाम् आचार्याणां। तद्विषये कौमुदीकृता उच्यते तद् भाष्य विरुद्धम् इदं कथनं शेव धातुः सकारादिः इति कथनं भाष्य विरुद्धम् अस्ति। भाष्यकारस्य मतम् एतादृशं नास्ति। अन्येषां लकाराणां रूपाणि वक्तव्यानि उक्तानि वा नहीं। लुटि सेविता लिटि सेविष्यते लोटि सेवतां लङि असेवत विधिलिङि सेवेत आशीर्लिङि सेविशिष्ट लुङि असेविष्ट लिङि असेविष्यत सर्वाणि रूपाणि पूर्वमेव उक्तानि। पुनरावृत्ति ही जाता। अग्रे द्वितीयः धातुः अस्ति गेव धातुः। रूपाणि तथैव भविष्यन्ति। लटि गेवते लिटि जिगेवे लुटि गेविता लिटि गेविष्यते लोटि गेवतां लङि अगेवत विधिलिङि गेवेत आशीर्लिङि गेविशिष्ट लुङि अगेविष्ट लिङि अगेविष्यत। अत्र सकारस्य स्थाने ककारः वर्तते। अग्रिमः धातुः अस्ति ग्लेव्रि धातुः। ग्लेव धातोः रूपाणि लटि ग्लेवते लिटि जिग्लेवे लुटि ग्लेविता लिटि ग्लेविष्यते लोटि ग्लेवतां लङि अग्लेवत विधिलिङि ग्लेवेत आशीर्लिङि ग्लेविशिष्ट लुङि अग्लेविष्ट लिङि अग्लेविष्यत। ततः परं पेव धातुः अस्ति। लटि पेवते लिटि पिपेवे लुटि पेविता लिटि पेविष्यते लोटि पेवतां लङि अपेवत विधिलिङि पेवेत आशीर्लिङि पेविशिष्ट लुङि अपेविष्ट लिङि अपेविष्यत। ततः मेव धातुः वर्तते। सेवातः मेवा भवति। सेवा अपि वर्तते। सेवायाम् अर्थे मेवा अपि वर्तते। मेव धातोः रूपाणि लटि मेवते लिटि मिमेवे लुटि मेविता लिटि मेविष्यते लोटि मेवतां लङि अमेवत विधिलिङि मेवेत आशीर्लिङि मेविशिष्ट लुङि अमेविष्ट लिङि अमेविष्यत।
ततः परम म्लेव धातुः लटि म्लेवते लिटि मिम्लेवे लुटि म्लेविता लिटि म्लेविष्यते लोटि म्लेवताम लङि अम्लेवता विधिलिंगि म्लेवेत आशीर्लिंगि म्लेविशिष्ट लुङि अम्लेविष्ट लिंगि अम्लेविष्यत परिनिविभ्य इति षत्वम् उक्तमेव परिसेवते सुषेवे अयम सोपदेशोपि इति न्यासकारादयः तद्भाष्य विरुद्धम् इति एताः पंक्तयः उक्ताः गेवते जिगेवे गेव धातोः रूपाणि लटि लिटि च जिग्लेवे ग्लेव धातोः पिपेवे पेव धातोः मेवते म्लेवते इति मेव म्लेव धातोः लटि रूपाणि उक्तानि शेव्री खेव्री क्रेव्री इत्यप्येके एके अन्य आचार्याः सेवनार्थकेषु धातुषु एतेषां त्रयाणाम् अपि धातूनां पाठं मन्यन्ते ते धातवः सन्ति शेव तालव्यादिः पूर्वम् उक्तः दन्त्यादिः धात्वादेः सह इति मूर्धन्यस्य सकारादेशे अयं तालव्यादिः खेव क्रेव एतेषां धातूनाम् अपि रूपाणि तथैव वक्तव्यानि शेव धातोः लटि शेवते लिटि शिशेवे लुटि शेविता लिटि शेविष्यते लोटि शेवतां लङि अशेवत विधिलिंगि शेवेत आशीर्लिंगि शेविशिष्ट लुङि अशेविष्ट लृङि अशेविष्यत खेव धातोः लटि खेवते लिटि चिखेवे लुटि खेविता लिटि खेविष्यते लोटि खेवतां लङि अखेवत विधिलिंगि खेवेत आशीर्लिंगि खेविशिष्ट लुङि अखेविष्ट लृङि अखेविष्यत क्रेव धातोः लटि क्रेवते लिटि चिक्रेवे लुटि क्रेविता लिटि क्रेविष्यते लोटि क्रेवतां लङि अक्रेवत विधिलिंगि क्रेवेत आशीर्लिंगि क्रेविशिष्ट लुङि अक्रेविष्ट लृङि अक्रेविष्यत अग्रे धातुः वर्तते रेब्रि प्लवगतौ प्लवगतिः नाम प्लुतगतिः प्लुत्या गमनम् उछल उछल कर चलना हिंदी भाषायां भवति अस्य धातोः रूपाणि लटि रेवते लिटि रिरेवे लुटि रेविता लिटि रेविष्यते लोटि रेवतां लङि अरेवता विधिलिंगि रेवेत आशीर्लिंगि रेविशिष्ट लुङि अरेविष्ट लृङि अरेविष्यत एवं प्रकारेण अनुदात्ताः ये धातवः उक्ताः रेवत्यन्ताः अथ रेवत्यन्ताः अनुदात्तेतः इति यदुक्तं तत् सम्पन्नम् रेवत्यन्ताः अनुदात्ताः धातवः कथिताः अग्रे परस्मैपदिनः धातवः आगच्छन्ति अवत्यन्ताः परस्मैपदिनः मभ्य बंधने इति धातुम् आरभ्य रक्षणार्थक अवधातु पर्यन्तं ये धातवः उच्यन्ते ते सर्वे परस्मैपदिनः सन्ति इति प्रतिज्ञातं पूर्वम् अग्रे पाठः अत्रैव विरम्यते द्वितीये दिवसे अग्रिम ग्रन्थस्य पाठो भविष्यति अत्रैव पाठविरामो भवतु ओम शांति शांति शांति।